इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः पुनीतत्रिपाठी। आदौ मुख्यवार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य बनारस रेलस्थानकात् चतुर्णां नूतनानां वन्दे भारत एक्सप्रेस रेलयानानां हरितध्वजं प्रदर्शितवान्। अस्मिन् अवसरे सः अवदत् यत् वन्दे भारत, नमो भारत, अमृत भारत इत्यादीनि रेलयानानि भारतीय रेल इत्यस्य आगामिकालस्य आधारः अभवत्। बिहार विधानसभा निर्वाचनस्य अन्तिमचरणस्य निर्वाचनप्रचारः इतोपि तीव्रम् अभवत्। शीर्षनेतारः अन्तिमसमये मतदातॄन् प्रार्थयन्ति। संसदीयकार्याणां मन्त्री किरेन रिजिजुः अद्य सूचितवान् यत् राष्ट्रपतिः द्रौपदी मुर्मुः दिसम्बर 1 दिनाङ्कात् 29 दिसम्बर पर्यन्तं संसदः शीतकालीनसत्रम् आयोजनाय सर्वकारस्य प्रस्तावं स्वीकृतवती इति। राष्ट्रपति द्रौपदी मुर्मु अंगोला बोत्स्वाना देशयोः राजकीययात्रायां वर्तते। सा अद्य रात्रौ अंगोला देशं प्राप्स्यति। अपि च क्रिकेट क्रीडायाम् अद्य ब्रिस्बेन् नगरस्य गावायां भारत ऑस्ट्रेलिया देशयोः मध्ये अन्तिमा 20-20 क्रीडा वृष्ट्या बाधितः, येन भारतेन 2-1 अङ्काभ्यां श्रृङ्खला विजिता। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी अद्य बनारस रेलस्थानकात् चतुर्णां नूतनानां वन्दे भारत एक्सप्रेस रेलयानानां हरितध्वजं प्रदर्शितवान्। अस्मिन् अवसरे सः अवदत् यत् वन्दे भारत, नमो भारत, अमृत भारत इत्यादीनि रेलयानानि भारतीय रेल इत्यस्य आगामिकालस्य आधारः अभवत्। अद्य बनारस, खजुराहो, लखनऊ, सहारनपुर, फिरोजपुर, दिल्ली तथा एर्नाकुलम, बेंगलुरु इति चतुर्णां नूतनानां वन्दे भारत रेलयानानाम् उद्घाटनेन देशे प्रचलितानां वन्दे भारत रेलयानानां संख्या 60,100तोप्यधिका जाता। आज वंदे भारत, नमो भारत और अमृत भारत जैसी ट्रेनें भारतीय रेलवे की अगली पीढ़ी की नींव तैयार कर रही है। ये भारतीय रेलवे को ट्रांसफॉर्म करने का एक पूरा अभियान है। वंदे भारत भारतीयों की, भारतीयों द्वारा, भारतीयों के लिए बनाई हुई ट्रेन है, जिस पर हर भारतीय को गर्व है। प्रधानमन्त्री अवदत् यत् विश्वस्य विकसितेषु देशेषु आधारभूतसंरचनाः तेषाम् आर्थिकवृद्धौ महत्वपूर्णां भूमिकां निर्वहन्ति इति। प्रधानमन्त्री नरेन्द्र मोदी अद्य नवदिल्ल्यां सर्वोच्चन्यायालये विधिसहायता वितरणतन्त्रस्य सुदृढीकरणविषये राष्ट्रियसम्मेलनम् उद्घाटितवान्। सः नालसा इत्यस्य सामुदायिक मध्यस्थता मॉड्यूल प्रशिक्षण मॉड्यूल इत्यस्य अपि उद्घाटनं कृतवान्। तेनोक्तं यत् सामाजिक न्यायः तदा एव सम्भवः यदा सर्वेभ्यः न्यायः प्राप्यते, तथा च विधि अभिलेखाः स्थानीयभाषासु उपलभ्यन्ते इति। बिहार विधानसभा निर्वाचनस्य अन्तिमचरणस्य निर्वाचनप्रचारः इतोपि तीव्रम् अभवत्। शीर्षनेतारः अन्तिमसमये मतदातॄन् प्रार्थयन्ति। प्रधानमन्त्री नरेन्द्र मोदी सीतामढ़ी बेतिया नगरयोः जनसभां सम्बोधयन् अवदत् यत् एनडीए बिहारस्य परम्परायाः विकासस्य संरक्षणाय च केन्द्रितः अस्ति। मुख्यमन्त्री नीतीश कुमारः 2025-तमवर्षात् आरभ्य शिक्षायाः, स्वास्थ्यस्य च उन्नत्यै अवधानं प्रदत्तवान्। तत्रैव वीआईपी प्रमुखः मुकेश सहनी इत्येषः अवदत् यत् यूनः परिवर्तनम् इच्छन्ति। जनसुराजदलस्य संस्थापकः प्रशान्त किशोरः वृत्त्यावसराणां समवायानां च अभावे एनडीए दलस्य आलोचनाम् अकरोत्। पूर्णिया नगरे गृहमन्त्री अमित शाह आरजेडी तथा कांग्रेस दले मतदातॄन् भ्रामयन्ति इति आरोपितवान्। तेनोक्तं यत् बिहारराज्यं पुनः अपराधस्य, अन्धकारस्य च युगं न प्रत्यागमिष्यति। कटिहारनगरे कांग्रेस नेत्री प्रियंका गांधी अवदत् यत् महागठबन्धनं सर्वेभ्यः वर्गेभ्यः समानप्रतिनिधित्वाय प्रतिबद्धः अस्ति, तथा च सर्वसमावेशी विकासाय जाति आधारित जनगणनायाः समर्थनमपि करोति। प्रियाः श्रोतारः, संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते।
सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in वेबसाइट इत्यत्र अथ न्यूज़ ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। संसदीय कार्याणां मन्त्री किरेन रिजिजुः अद्य सूचितवान् यत् राष्ट्रपतिः द्रौपदी मुर्मुः दिसम्बर 1 दिनाङ्कात् 29 दिसम्बर पर्यन्तं संसदः शीतकालीन सत्रम् आयोजनाय सर्वकारस्य प्रस्तावं स्वीकृतवती इति। सामाजिकान्तर्जालीय सन्देशे श्री रिजिजुः अवदत् यत् सर्वकारः एकं रचनात्मकम् अर्थपूर्णं च सत्रस्य कल्पनां करोति यत् लोकतन्त्रं सुदृढं करोति। राष्ट्रपतिः द्रौपदी मुर्मुः अंगोला बोत्स्वाना देशयोः राजकीय यात्रायां वर्तते। सा अद्य रात्रौ अंगोला देशं प्राप्स्यति। एषा यात्रा एतौ अफ्रीका देशौ प्रति कस्यापि भारतीय राष्ट्रप्रमुखस्य प्रथमा यात्रा अस्ति। नवम्बर मासस्य 13 दिनाङ्कपर्यन्तं प्रवर्तमानायाम् अस्यां यात्रायां विद्यमानद्वैपाक्षिकसम्बन्धानां समीक्षा, नूतनेषु क्षेत्रेषु सहकारस्य सम्भावनानां च अन्वेषणमपि भविष्यति। चीता परियोजनायां बोत्स्वाना देशेन सह सहकारस्य प्रगतिः अपि कार्यसूच्याम् अन्तर्भवति। वित्तमन्त्री निर्मला सीतारामन इत्यनया अद्य असम राज्यस्य विश्वनाथ जनपदस्य भोलागुरी स्थले स्वाहिद कनकलता बरुआ राज्य विश्वविद्यालयः इति प्रौद्योगिक व्यावसायिक शिक्षायाः क्षेत्रे केन्द्रीकृतस्य राज्यस्य प्रथम विश्वविद्यालयस्य शिलान्यासं कृतम्। विश्वविद्यालयः आधुनिक प्रौद्योगिकीषु पाठ्यक्रमं प्रदास्यति। परिसरः 140,200 यावत् एकड़मिते क्षेत्रे विस्तृतः भविष्यति। अस्मिन् अवसरे मुख्यमन्त्री हेमन्त बिश्वा शर्मा अपि उपस्थितः आसीत्। जम्मूकश्मीरप्रदेशे गतरात्रौ कुपवाड़ा जनपदस्य केरन सेक्टर इत्यत्र सुरक्षाबलैः सह जाते संघर्षे 2 बलात् प्रवेशरतौ जनौ मारितौ। सेनायाः प्रवक्त्रानुसारं LOC इत्यस्य अस्मिन् भागे अन्तः प्रवेष्टुं प्रयतमानानाम् आतङ्कवादिनां समूहं सैनिकाः अवरोधितवन्तः। सः अवदत् यत् उभयोः मध्ये संघर्षः अभवत् तदा प्रचण्डः गोलिकाप्रहारः अभवत् यस्मिन् 2 अज्ञातौ मारितौ। उपराष्ट्रपतिः CP राधाकृष्णन् इत्यनेन अद्य जैन पाण्डुलिपीनां संरक्षणार्थं भारत सर्वकारस्य ज्ञानभारतम् अभियानस्य प्रशंसा कृता। सः नवदिल्ल्याम् आचार्य हंसरत्न सूरीश्वर महाभागस्य 8मे 80+ उपवास पारण समारोहे भाषमाणः एतदुक्तवान्। प्राकृतभाषायाः शास्त्रीयभाषारूपेण स्वीकृतिम् अपि सः प्रशंसितवान्। भाषणकाले उपराष्ट्रपतिः शान्त्यै वैश्विकमान्यतायै च जैनधर्मस्य गूढयोगदानं प्रकाशितवान्। अस्मिन् अवसरे श्रीराधाकृष्णन्वर्यः तमिलसाहित्ये संस्कृतौ च जैनधर्मस्य ऐतिहासिकप्रभावमपि उल्लेखितवान्। केन्द्रीय आवासन नगर कार्यमन्त्री मनोहर लाल खट्टर इत्यनेन शुक्रवासरे उक्तं यत् नगरीकरणं विकसितभारतस्य मार्गः अस्ति। एतत् नागरिककेन्द्रितं सर्वसमावेशीयं सुस्थिरं च भवेदिति। नवदिल्ल्यां 25अधिक-200 राष्ट्रीय नगर सम्मेलनस्य उद्घाटनसत्रं सम्बोधयन् सः अवदत् यत् गतदशके नगरीय निवेशः द्रुतगत्या वर्धमानः अस्ति, येन स्वच्छ स्वस्थ समृद्ध नगराणां निर्माणाय सर्वकारस्य प्रयत्नाः अधोरेखिताः। मन्त्रिणा क्षमतावर्धनाय अमृतगानं जल हि जीवनं समेत्य अनेकानि उपक्रमाणि प्रारब्धानि। सः अर्बन इन्वेस्टमेंट विंडो इत्यस्य अपि अनावरणं कृतवान्। सः अर्बन इंफ्रास्ट्रक्चर परियोजनासु निवेशं सुकरं कर्तुं नूतनः मञ्चः अस्ति इति उक्तवान्। क्रिकेट क्रीडायाम् अद्य ब्रिस्बेन नगरस्य गवायां भारत ऑस्ट्रेलिया देशयोः मध्ये अन्तिमा 20-20 क्रीडा वृष्ट्या बाधितः, येन भारतेन 1-2 अङ्काभ्यां श्रृङ्खला विजिता इति वार्ताः।